ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् एकोनत्रिंशं दशकम् देवानाम् अमृतोपलब्धिप्रकारवर्णनम्। उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् अशरणान् अनुनीय देवान् सद्यस्तिरोदधितदेव भवत्प्रभावात् उद्यत्स्वयूत्य कलहा दितिजा बभूवुः। श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रतिययुस्त्वदुरोजकुम्भे। का त्वं मृगाक्षि विभजस्व सुधाम् इमामिति आरूढरागविवशान् अभियाचतोमून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितान् अतानीहि। मोदात् सुधाकलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहध्वम् इति ब्रुवाणा पङ्क्तिप्रभेद विनिवेशितदेवदैत्या लीलाविलासगतिभिः समदा सुधां ताम् अस्मास्वियं प्रणयिनी इत्यसुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगः निजरूपमेत्य स्वर्भानुम् अर्धपरिपीतसुदं व्यलावीः। त्वत्तः सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेतमूर्च्छति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिह आविरासीः। त्वं कालनेमिम् अथ मालिमुखान् जगन्थ शक्रो जघान बलिजम्बवलान् सपाकान् शुष्कार्द्र दुष्करवधे नमुचौचलूने फेनेन नारदगिरा न्यरुणोरणं त्वं योषा वपुर्दनुजमोहनमाहितं ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समं गिरिजया च गतपदं ते स्तुत्वाब्रवीत् अभिमतं त्वमतोतिरोदाः। आरामसीमनि च कन्दुकघातलीला लोलायमाननयनां कमनीं मनोज्ञां त्वामेव वीक्ष्य विगलद्वसनां मनोभू वेगात् अनङ्गरिपु अङ्गसमालिलिङ्ग भूयोऽपि विद्रुतवतीम् उपधाव्य देवः वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वम् उवाच देव्यै तत्तादृशस्त्वम् अववातनिकेतनाथ। ॐ तत्सत्। इति श्रीमन्नारायणीये एकोनत्रिंशं दशकं समाप्तं। श्रीहरये नमः। रमारमण गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु।